ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अचसन्धिप्रकरणे भवामः। तस्य प्रकरणस्य अस्माभिः 18 पाठः गतपाठः कृतः। तस्मिन् पाठे तत्र लाकृतिः इति प्रयोगे कश्चन विशेषः पठितः। सः कः विशेषः इति चेत् लाकृतिः इत्यत्र नाम लृ आकृतिः इत्यवस्थायां लृ इत्यस्य यणादेशे कर्तव्ये तत्र यत्किञ्चित् स्थानसाम्यमादाय वकारः अपि प्राप्तः, पूर्णतया स्थानसाम्यमादाय लकारः ल इति व्यञ्जनमपि प्राप्तं। तर्हि उभयोः मध्ये कतरस्य तत्र आदेशः लृ इति स्वरवर्णस्य स्थाने भवतु इति एतदर्थं तत्र उक्तं यत् अत्र परविप्रतिषेधः नाम शब्दपरविप्रतिषेधमाश्रित्य तत्र परतः यः शब्दः तत्र वर्तते अथवा परतः यः वर्णः तत्र शब्दयतेन तत्र वर्णः अपि गृहीतुं शक्यः। शब्दः वर्णात्मकोऽपि भवितुमर्हति, शब्दसङ्घातात्मकोऽपि भवितुमर्हति। नाम शब्दसमूहात्मकस्यापि शब्द इति व्यवहारः, शब्दस्य अपि शब्द इति व्यवहारः तु अस्ति एव। भवतु एवं तर्हि यणवर्णे यः परतः भवति ल इति तस्य एव बलीयस्त्वम् इत्यत्र अत्र भवति। कुतः? विप्रतिषेधत्वात् नाम तुल्यबलविरोधत्वात् अथवा अपवादत्वात्। येन नाप्राप्ते यो विधिरारभ्यते सः तस्य अपवादः इति अपवादलक्षणम् अस्माभिः पठितम् एव। अतः अत्र लाकृति लृ आकृतिः इत्यत्र वकारादेशः लृ इति स्वरस्य स्थाने न भवति, अपि तु तत्र लकारादेशः एव ल इति व्यञ्जनादेशः एव लृ इति स्वरस्य स्थाने भवति इत्यर्थः। अतः लाकृतिः इति प्रयोगः सिद्ध्यति इत्यर्थः। तदनन्तरम् अस्माभिः अनचिच इति द्वित्वस्य निषेधप्रकरणस्य सूत्रं तत्र पठितम्। आरब्धं सूत्रं नादिन्याक्रोशे पुत्रस्य इति। तस्य पदच्छेदः सूत्रार्थादिकं सर्वं दृष्टं। पुत्रशब्दस्य न द्वे स्तः आदिनि शब्दे परे आक्रोशे गम्यमाने इति सूत्रं दृष्टम्। उदाहरणञ्च एकं साधितं पुत्रादिनि त्वमसि पापे इति। हे पापे त्वं पुत्रादिनि असि। पुत्रान् अत्तुं शीलम् अस्याः अथवा यस्याः स पुत्रादिनी भवति इति तत्र व्युत्पत्तिप्रकारेणापि अस्माभिः आदिनीशब्दस्य तत्र पुत्रादिनीशब्दस्य तत्र समासादिव्यवस्था अपि दृष्टा। तत्र पुत्रघातिनीत्यर्थः इति व्याख्यास्था अन्तिमा पङ्क्तिः गतपाठे अस्माभिः पठिता। गतपाठस्य अन्तिमा पङ्क्तिः पठिता। इदानीं तत्र हरदत्तविचारं पुरस्कृत्य यः विचारः अस्माभिः आरब्धः एव आसीत्, हरदत्तस्य परिचयदृष्ट्या तेन अत्र यः स्वकीयः विचारः अत्र उपस्थापितः, नाम गतपाठे अस्माभिः हरदत्तस्य परिचयः मात्रम् एव कृतं, हरदत्तः कः इति। अधुना तेन अत्र सूत्रविषये किम् उच्यमानं वर्तते तस्याः पङ्क्तेः समन्वयनं तु अधुना करिष्यते। अस्तु, तर्हि
पुत्रादिनी त्वमसि पापे इत्यत्र द्वित्वं न जातं निषेधः द्वित्वस्य कृतः नादिन्याक्रोशे पुत्रस्य अपि च उदाहरणस्य अस्माभिः अर्थः अपि दृष्टः आक्रोशार्थः अत्र गम्यमानः भवति इत्यादि सर्वम् अस्माभिः दृष्टम् अतः इदानीं तत्र अग्रे यः विचारः अस्ति तं विचारं पुरस्कृत्य वयं चिन्तनं करिष्यामः। आम्, हरदत्तमतं किं भवति इति चेत् तां पङ्क्तिं पुनः पठामः। एवञ्च 19 पाठः अस्य अत्सन्धिप्रकरणस्य अत्र भवति आरब्धः। तत्रोक्तम् ईदृशाक्रोशस्य नाम कीदृशः आक्रोशः? अयि पापे त्वं पुत्रादिनी असि, त्वं पुत्रादिनी असि इति आक्रोशपूर्वकं तत्र स्त्रियः काञ्चित् स्त्रीं प्रति एवं रीत्या व्यवहरन्ति इत्यर्थः। एवं खलु? तर्हि किमुक्तवान्? ईदृश आक्रोशस्य नाम ईदृशस्य आक्रोशस्य प्रायेण स्त्रीष्वेव सम्भवात् सूत्रे आदिनी इति ण्यन्तमेव विवक्षितम् इति हरदत्तः। अन्यथा विशेषेण स्त्रीलिङ्गे एव तत्र निर्देशः कुतः? परन्तु लोके एतादृशः आक्रोशपरकः व्यवहारः यः वर्तते सः व्यवहारः स्त्रीष्वेव दृश्यते आधिक्येन इति प्रायेण इत्युक्तवान्। अतः सूत्रे ण्यन्तमेव विवक्षितं। नाम आदिनी इति यः शब्दः वर्तते सः ण्यन्तः एव विवक्षितः इति। नाम स्त्रीलिङ्गस्थम् एव अत्र उदाहरणं भवति इत्यर्थः। पुल्लिङ्गे अथवा लिङ्गान्तरे अत्र उदाहरणं न सम्भवति इति हरदत्तस्य आशयः। हरदत्तश्च कः? किमर्थं तस्य व्याकरणजगति प्रसिद्धिः अथवा विद्वल्लोके कुतः प्रसिद्धिः इति गतपाठे अस्माभिः चर्चितमेव। अग्रे तत्र उक्तं माधवोऽप्येवम् इति। नाम माधवः अपि एवमेव, कश्चन व्याकरणस्य आचार्यः माधवः, सः अपि एवमेव अभिप्रैति। अस्तु, अग्रे कथयति। अत्र उकारात् परस्य तकारस्य अनचिचेति प्राप्ते द्वित्वं निषिध्यते इति। तत्तु अस्माभिः विचारितमेव पूर्वम्। अस्तु, व्याख्यात्रापि उक्तम्, अतः तदपि अस्माभिः पठितम् अत्र। नाम अनुचिच इति तकारस्य द्वित्वाय प्राप्तं, परन्तु न आदिन्याम् आक्रोशे गम्यमाने तद्द्वित्वम् इति विधानेन अत्र द्वित्वं न भवति, एकः एव तकारः भवति इत्यर्थः। अग्रे कथयति। रेफस्य तु न क्वापि द्वित्वप्रसक्तिः इति अनुपदमेव वक्ष्यते, समीचीनम् इति द्वितीयवारम् अधुना उक्तवान्। प्रथमवारं कुत्र उक्तवान् स्मरन्ति वा? धात्रंशः इत्यत्र उक्तवान्। अतः पुनः तत्र गत्वा पश्यन्तु एकवारं। धात्रंशः इति व्याख्यानम् अग्रे पश्यन्तु। व्याख्याने किमुक्तवान्? अत्र तकारस्य एव द्वित्वं न तु रेफस्य इति अनुपदमेव वक्ष्यते अचोरहाभ्याम् इत्यत्र। तद्वद अत्रापि पुत्रस्य इत्यत्रापि यः रेफः वर्तते तस्य रेफस्य तु द्वित्वं न भवति। यद्यपि प्राप्तम् इति इव भाति, नाम अनचिच इति तत्र प्राप्तम् इति इव भाति, परन्तु तथापि तत्र द्वित्वं न भवति। एवं किल? नाम तस्य क्वापि द्वित्वप्रसक्तिरेव नास्ति इति अनुपदमेव वक्ष्यते। क्व अचोरहाभ्यां द्वे इत्यस्य सूत्रस्य व्याख्याने इदं वक्ष्यते इत्यर्थः। एवं किल? अस्तु, तच्च तत्रैव द्रक्ष्यामः। अतः एतां पङ्क्तिं गतसूत्रे धात्रंशः इत्यत्र विद्यमानाञ्च पङ्क्तिद्वयमपि वयम् अचोरहाभ्यां द्वे इति सूत्रस्थं विचारं कृत्वा यदि पुनः एकवारं द्रक्ष्यामः तर्हि स्पष्टता भविष्यति। एवं किल? इति एतावन्तं विषयम् उक्त्वा ततः तत्र प्रत्युदाहरणं प्रस्तौति। पृच्छति आक्रोशे किमिति। मूले पृच्छति किम् आक्रोशे किम् इति। कथयति व्याख्यातास्य प्रश्नस्य
तत्र अर्थं स्फुटीकुर्वन् कथयति। आक्रोशे इत्यस्य किं प्रयोजनम् इत्यर्थः इति। आक्रोशे इत्यस्य प्रयोजनं किम् अस्ति? अग्रे पृच्छति, किं पृच्छायां जुगुप्सने इत्यव्ययवर्गे अमरः। किम् इति पृच्छायां भवति, किमपि प्रष्टव्यं यदि पृच्छां कर्तुं किमः प्रयोगः क्रियते, अथवा जुगुप्सने, जुगुप्सनार्थे अपि किम् उपयुज्यते। जुगुप्सा निन्दा। स किं सखा साधु न शास्ति यो दीपम् इत्यादिषु किं सखा, तत्र किम् इति निन्दार्थे उपयुज्यते। परन्तु अत्र तु निन्दार्थे नास्ति, अत्र तु पृच्छायाम् अर्थे किम् इति प्रयुक्तं वर्तते। क्व तत्र आक्रोशे किम् इति। आक्रोशे इत्यस्य किं प्रयोजनम् इत्यर्थः अग्रे कथयति। अस्तु, किं शब्दस्य अर्थः उक्तः, तदनन्तरं किं कथयति। एवम् उत्तरत्राप्येवं जातीयकेषु द्रष्टव्यम् इति। नाम उत्तरत्र इतः परं किम् इति आदाय यत्र प्रश्नः करिष्यते, अथवा किम् इति आदाय वाक्यं यत्र उपस्थापयिष्यते ग्रन्थकारेण, तत्र तत् किम् इति पृच्छायां प्रयुक्तं वर्तते इत्यर्थः। नाम प्रश्नकरणार्थे प्रयुक्तं वर्तते इत्यर्थः। अस्तु, इदं तु आक्रोशे किमिति यद् प्रत्युदाहरणम् उपस्थापयता यः प्रश्नः कृतः, नाम आक्रोशेति किन्निमित्तं, किं प्रयोजनं तस्य इति तावतः भागस्य स्पष्टीकरणं कृतम्। अग्रे कथयति, तत्त्वकथने इति। एवं किल, मूले पश्यन्तु, प्रयोजनं कथयति। नाम तत्त्वकथने द्विवचनं भवत्येव इति। अस्य वचनस्य अभिप्रायः एषः अस्ति। नाम यत्र आक्रोशः नास्ति, परन्तु वास्तविकता यत्र कथ्यमाना वर्तते, यत्र सत्यमपि काचित् स्वकीयान् पुत्रान् खादति, एवं खलु, या वास्तविकता एव अस्ति, यत्र तत्त्वकथनम् एव अस्ति, यस्याः स्वभावः एव भवति यत् तया स्वकीयाः पुत्राः अथवा स्वकीयानि अपत्यानि तत्र मरणानन्तरं भक्षणीयानि एव, सौभाग्यवशादेव कानिचन इतस्ततः यदि लुप्तानि भवन्ति तानि जीवन्ति, अन्यथा न जीवन्ति। अतः एतादृशतत्त्वकथने तु द्वित्वं भवत्येव। अतः आक्रोशे इति ग्रहणं कुतः इति चेत्, यत्र प्रसङ्गे पुत्रादीनि इति शब्दे उच्चारिते आक्रोशः न गम्यमानः वर्तते, परन्तु वास्तविकता एव सा इति प्रतिपाद्यमानं वर्तते, तत्र तु द्विर्वचनं न भवति। अतः आक्रोशे गम्यमाने एव द्विर्वचनं भवतु। आक्रोशः यत्र नास्ति, परन्तु वास्तविकता कथनं वर्तते, तत्त्वकथनं यत्र वर्तते, तत्र तु द्वित्वं मा भवतु। एतदर्थम् आक्रोशे ग्रहणम् इति। तर्हि आक्रोशः यत्र न जायमानः भवति तत्र किमुदाहरणम् इति चेत् इदमेव उदाहरणं, परन्तु तत्र कथयति, व्याख्यातारं पश्यन्तु, यस्याः पुत्राः स्वयमेव म्रियन्ते, एवं किल, तां प्रति पुत्रादिनी इति वस्तुस्थितिकथने तु न द्वित्वनिषेधः, तत्र निन्दायाः अप्रतीतेः इत्यर्थः। एवं खलु, नाम यस्याः पुत्राः स्वयमेव मरणं प्राप्नुवन्ति, एवं किल। तत्र फुट्नोट् किमपि दत्तमस्ति सम्पादकेन, मम पुस्तकस्य सम्पादकेन, भवतामपि अस्ति यदि पश्यन्तु अथवा शृण्वन्तु। स्वयमेव, यस्याः पुत्राः स्वयमेव इत्यत्र पादटिप्पणिः प्रदत्ता वर्तते। कथम्, अत्र सर्पिणी इति मूलपाठो न टीकाकर्तुः सम्मतः इति प्रतिभाति। युक्तस्तु सः इति पुस्तकान्तरे सर्वत्रोपलम्भः चेह अपि निवेशितः इति। नाम मूले तत्र सर्पिणी इति पाठः नास्ति इति टीकाकर्तुः, नाम अस्य बालमनोरमायाः टीकाकर्तुः
इत्थं सम्मतं वर्तते इति प्रतिभाति। परन्तु सः युक्तः एव इति कथयति। अस्तु, भवतु, मूलं गच्छामः। नाम मूले यः सर्पिणी इति यद् विशेषणं दत्तम् अस्ति तद् टीकाकर्तुः मते नास्ति इति। अतः किं नाम तस्य पङ्क्तिं पठित्वैव इदं ज्ञायते इत्यर्थः। सः किं कथयति पश्यन्तु। तत्त्वकथने इत्यत्र किं कथयति, नाम यस्याः पुत्राः स्वयमेव म्रियन्ते तां प्रति पुत्रादिनी इति वस्तुस्थितिकथने तु न द्वित्वनिषेधः तत्र न द्वित्वनिषेधः नदितृनिषेधः इत्यतः अनन्तरं विसर्गः स्थापनीयः नास्ति मम टीकायां, भवतामस्ति चेत् वरं। नदित्वनिषेधः तत्र निन्दायाः अप्रतीतेः इत्यर्थः। नाम तत्र निन्दा गम्यमाना नास्ति, निन्दायाः अप्रतीतिरेव अस्ति, एवं खलु। नाम सा स्वकीयान् पुत्रान् न हन्ति, परन्तु स्वयमेव तस्याः पुत्राः मरणं प्राप्नुवन्ति इति। परन्तु पुत्रादिनी सर्पिणी इत्यत्र यदि सर्पिणी इत्यपि पाठः मूले अस्ति तर्हि तु सर्पिण्याः पुत्राः अथवा अपत्यानि स्वयमेव म्रियेरन् इति तु नास्ति। कुतः नास्ति? सर्पिणी स्वयमेव तत्र भक्षणं करोति स्व अपत्यानां, तथा सर्पाणां स्वभावः भवति। कश्चन एव विरलः एव सर्पः तत्र सौभाग्यवशात् तस्याः अपत्यभूतः यः नाम सर्पापत्यं यद् भवति तत् सौभाग्यवशात् इतस्ततः भ्रमवशात् कश्चन रक्षितः भवति, अन्यथा सा खादति इत्यपि लोके प्रसिद्धिरस्ति। तर्हि तु तस्याः पुत्रास्तु स्वयं न म्रियन्ते खलु, सा खादति, तस्याः स्वभावः। क्षुद्रयोनित्वात् तस्यां सर्पिण्याम् अयं विवेकः नास्ति यत् अपत्यभूताः मदीयाः एव एतेन भक्षणीयाः, परन्तु तस्याः तथा प्रवृत्तिः अस्ति, सा खादति, एवं खलु। परन्तु व्याख्यातुः समन्वयनं दृष्ट्वा भासते यद् अत्र सर्पिणी इति पाठः मूले नास्ति, यतः सर्पिणी इति विषयस्य चर्चामेव न कृतवान्। किं कथितवान्? यस्याः पुत्राः स्वयमेव म्रियन्ते तां प्रति पुत्रादिनी वस्तुस्थितिः इति। एवं किल। अतः तत्र एतां पङ्क्तिं दृष्ट्वा भासते यत् मूले सर्पिणी नास्ति अपि इति। यतः सर्पिण्याः पुत्रः स्वयमेव म्रियेरन् इति कथं भवितुमर्हति? म्रियेरन्नपि न मरणं प्राप्नुवन्ति इति न उच्यते। मरणं प्राप्नुयुरपि स्वयमपि मरणं प्राप्नुयुः, परन्तु विशिष्य सर्पिण्याः नामोल्लेखः अथवा सर्पिण्याः विवरणविशेषः व्याख्यात्रा न कृतः। अतः मूले व्याख्यातुः समये सर्पिणीशब्दरहिता अपि एषा पङ्क्तिः आसीत् मूले इत्यर्थः। अतः भवतु, अस्माकं पुरतः तु पाठः अस्ति एव, अतः अस्माभिः पाठं सर्पिणी इति शब्दस्य पाठमादाय एव तत्र समन्वयनं कर्तव्यम् इति स्मर्तव्यम्। एवञ्च तत्र तत्त्वकथनं यत्र कर्तव्यं वर्तते, नाम आक्रोशः यत्र न गम्यमानः भवति, वास्तविकता तत्र यत्र भवति, तत्त्वकथनं नाम वास्तविकता यत्र भवति तत्र तु द्वित्वं भवत्येव। अतः पुत्रादिनी सर्पिणी इत्यत्र अचः परस्य यरः नाम तकारस्य इत्यस्य तत्र द्वित्वं भवत्येव। केन? अनचि च इत्यनेन। अतः पुत्रादिनी सर्पिणी इति उदाहरणं सिद्धं भवति इत्येतावान् विषयः अत्र वर्तते। तदनन्तरम् अत्र वार्तिकञ्च एवं भवति। तत्परे च इति तत्र तत्परे च न अस्य विग्रहः कथं कर्तव्यः? सः परः यस्मात् सः तत्परः किल। सः परः यस्मात् सः तत्परः, तस्मिन् तत्परे इति।
अत्र बहुव्रीहि समासः भवति। तत्र सप्तमीविभक्तेः एकवचनं भवति तत्परे इति। च इति अव्ययं भवति। व्याख्याता कथयति अग्रे वार्तिकमेतत् नाम इदं वार्तिकम् अस्ति भोः इति। ततः कथयति आदिनिशब्दः परः यस्मात् सः तत्परः। क्षन्तव्यः इति विग्रहस्तु उक्तः एव। न एषः विग्रहः वक्तव्यः अस्ति। किमुक्तवान्? सः इत्यनेन कः ग्राह्यः? विग्रहे आदिनिशब्दः ग्राह्यः। अतः सः नाम आदिनिशब्दः परः यस्मात्, यस्मात् शब्दात् परतः वर्तते, सः तत्परः। एवं किल? तर्हि आदिनि कथयति अग्रे वार्तिकस्य अर्थं कथयति। आदिनिशब्दपरके पुत्रशब्दे च परे। एवं किल? नाम आदिनिशब्दात् परतः पुत्रशब्दः भवति। नैव आदिनिशब्दात् परके पुत्रशब्दे नाम तादृशः पुत्रशब्दः यदा परतः भवति यस्मादपि परतः आदिनि इति शब्दः भवति। पुत्रशब्दावयवस्य यरो न द्वित्वम् इत्यर्थः। नाम पुत्रशब्दावयवभूतः यः वर्तते यर्, तस्य द्वित्वं न भवति इति तत्र अर्थः उच्यते। अवगतः वा? वार्तिकस्य अर्थं वयं पुनः पश्यामः यदि अवगम्येत। एवं मानवः। नाम पूर्वं तु आदिनिशब्दे परतः पुत्रशब्दस्य द्वित्वनिषेधः इति उक्तम्। इदानीं तु आदिनिशब्दः यस्मात् पुत्रशब्दात् परतः वर्तते तादृशे शब्दे परतः पुत्र इति शब्दस्य तत्र यद्वर्तते द्वित्वं तद्द्वित्वं न भवति इत्यर्थः। एवं किल? यथा उदाहरणम् अत्र साधनीयं वर्तते। पुत्रपुत्रादिनी त्वमसि पापे इति अस्ति उदाहरणं। हे पापे त्वं पुत्रपुत्रादिनी वर्तते। नाम पुत्रस्य पुत्राः ये वर्तन्ते तेषाम् अपि आदिनी वर्तते। नाम तेषामपि भक्षिका वर्तते, तेषां तानपि खादसि इति। एवं किल? अयमेव च अत्र अर्थः विवक्षितः तत्परे च इत्यनेन। नाम तच्छब्देन तदेव आदिनिशब्दः अत्र गृहीतः। सः परः यस्मात्, सः कस्मात् परः भवति? पुत्रशब्दात्। अतः तादृशपुत्रशब्दसहितस्य आदिनि इति शब्दस्य परतः इत्यर्थः भवति। आदिनिशब्दपरके तदेव अग्रे वार्तिकस्य अर्थं कथयन्नेव अस्ति। नाम आदिनिशब्दपरके पुत्रशब्दे च परे पुत्रशब्दावयवो यरो न द्वित्वम् इत्यर्थः इति। आदिनिशब्दः यदा परे भवति कस्माच्चित् पुत्रशब्दात् परतः तदा पुत्रशब्दस्य अवयवस्य यरो न द्वित्वं नाम प्रथमः पुत्रशब्दः यः वर्तते तस्मिन् यः वर्तते यर् तकारवर्णः तस्य तकारस्य लोपः न भवति। अतः एव तत्र उदाहरणं लभ्यते मूले पुत्रपुत्रादिनी त्वमसि पापे इति। अतः एतादृश सन्दर्भेषु तत्र यद् पुत्रशब्दे परतः अपि पूर्वं पुत्रशब्दः वर्तते तर्हि तस्य द्वित्वं न भवति इत्यर्थः। द्वित्वं तत्र न कर्तुं शक्यते इत्यर्थः। एवं किल? अग्रे किं कथयति? अत्र पूर्वस्य पुत्रशब्दस्य आदिनिशब्दे शब्दः परो न भवति द्वितीयपुत्रशब्देन व्यवधानात्। नाम द्वितीयपुत्रशब्दः यः वर्तते तेन मध्ये व्यवधानं क्रियते खलु। पुत्रशब्दात् आदिनिशब्दे परतः एव तत्र अणत्वम् उच्यते। एवं क्षन्तव्यः, द्वित्वस्य अभावः उच्यते। परन्तु
अत्र तु पुत्रशब्दात् परतः साक्षात् आदिनी शब्दः नास्ति। अत्र तु पुत्रशब्दात् परतः पुत्रशब्दः एव वर्तते। यतः उदाहरणं वयम् इदानीं पुत्रादिनी इति न साधयन्तः स्मः, अपि तु पुत्रपुत्रादिनी इति उदाहरणं साधयन्तः स्मः इति बुद्धौ स्थापनीयम्। एवं किल? अतः एव उक्तवन्तः किं नाम पुत्रस्य पुत्रान् अत्तीति विग्रहः अस्य पूर्वपदस्य इति अग्रे उदाहरणस्य स्पष्टतां कुर्वन् अस्ति। नाम पुत्रस्य पुत्रान् अत्तीति विग्रहः अत्र पूर्वपदस्य पुत्रशब्दस्य आदिनिशब्दे परतः द्वित्वं न भवति। द्वितीयपुत्रशब्देन व्यवधानात् इति अग्रे कथयति। अतः पूर्वसूत्रेण अप्राप्ते द्वित्वनिषेधे इदम् आरब्धं नाम केन? पूर्वसूत्रं किम्? एतदेव खलु नादिन्याक्रोशे पुत्रस्य इत्यनेन सूत्रेण इदम् आरब्धं। किम् आरब्धम्? इदं वार्तिकम् आरब्धम् इत्यर्थः किम्? तत्र तत्परे च इति वार्तिकम् आरब्धम् इत्यर्थः। एवञ्च एतद्वार्तिकगतः अयं विशेषः भवति। तत्र अग्रिममपि वार्तिकम् अस्माभिः अधुना पठ्यमानं वर्तते। वार्तिकमस्ति अग्रिमं वा हतजग्धयोः इति। तत्र वा इति अव्ययपदं भवति, विकल्पसूचकं। हतजग्धयोः इति तत्र हतश्च जग्धश्च हतजग्धौ तयोः हतजग्धयोः इति तत्र विग्रहः ज्ञातव्यः। सप्तमी विभक्तेः द्विवचनम् इदं भवति। तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषा अत्र उपतिष्ठते इति। एवं खलु? अतः वार्तिकस्य अर्थः उच्यमानः वर्तते वार्तिककारेण व्याख्यात्रा। तत् पश्यन्तु। हतशब्दे जग्धशब्दे च परे पुत्रशब्दावयवस्य यरः द्वित्वं वा स्यात् इत्यर्थः। नाम पुत्रशब्दात् परतः यदा हत इति शब्दः भवति अथवा पुत्रशब्दात् परतः जग्ध इति शब्दः भवति तदा पुत्रशब्दावयवस्य यः यर् नाम पुत्रशब्दावयवरूपः कः? यकारः। तस्य विकल्पेन द्वित्वं भवति। नाम एकस्मिन् पक्षे द्वित्वं भवति, अपरस्मिन् पक्षे द्वित्वं न च भवति इत्यर्थः। उदाहरणं तकारद्वित्वे रूपं किं? पुत्रहति इति मूले उदाहरणं दत्तं खलु। पुत्रहति इति। तर्हि तत्र तकारद्वित्वे रूपं कथं विग्रहः? पुत्रः हतः यया इति विग्रहः। कः समासः भवति? बहुव्रीहिसमासो भवति। एवं किल? अतः आदौ समासः भवति, ततः केन? शेषो बहुव्रीहि इत्यनेन। ततः प्रातिपदिकसंज्ञा सुब्लुक् इत्यादि सर्वं कृत्वा पुत्रहत इति लभ्यते। तत्र कथयति अग्रे पुत्रहत इत्यवस्थायाम् अग्रे किं कथयति व्याख्याता? अस्वाङ्गपूर्वपदाच्च इति ङीष् इति केचित्। नाम अत्र ङीष् भवति अस्वाङ्गपूर्वपदात् इत्यनेन। तच्च सूत्रमस्माभिः स्त्रीप्रत्ययप्रकरणे पठिष्यते। अतः तेन सूत्रेण अत्र ङीष् इति प्रत्ययः भवति। अतः पुत्रहती इति रूपं सिद्ध्यति इत्यर्थः। अग्रे उच्यते वस्तुतस्तु जातिपूर्वात् इत्यस्य तत्र अनुवृत्तेः गौरादित्वात् ङीष् इति युक्तम् इति। तत्र नाम अस्वाङ्गपूर्वपदात् इत्यत्र जातिपूर्वादिति अनुवर्तते इति। नाम अस्वाङ्गं यत् पूर्वपदं तद् जातिवाचकत्वं तस्य स्यात्।
एवं खलु। अतः इति पदस्य तत्र अनुवर्तनं भवति। अतः अस्वाङ्गपूर्वपदात् इत्यनेन अत्र ङीष् वक्तुं न शक्यते। कुतः? यतः पुत्र हत इत्यनयोः पूर्वपदं यद् वर्तते सः तद् जातिवाचकं नास्ति। इदञ्च रहस्यं स्त्रीप्रत्ययप्रकरणे स्पष्टीभविष्यति। अतः नाम अभिप्रायः एषः, अस्वाङ्गपूर्वपदात् इत्यनेन प्रकृते ङीष् न प्राप्तं भवति, परन्तु षिद्गौरादि तत्र गौरादित्वात् नाम षिद्गौरादिभ्यश्च इति सूत्रं वर्तते। तत्र गौरादिगणे अस्य अन्तर्भावः यदि क्रियते शब्दस्य कस्य पुत्रहतशब्दस्य, तर्हि गौरादिगणे पाठसामर्थ्यात् अस्मात् शब्दात् ङीष् भवति इति युक्तम् इति गौरादित्वादेव ङीषवचनस्य अत्र कथनं युक्तियुक्तं वर्तते इति व्याख्याता कथयति। अग्रे कथयति, पुत्रघातसाहसस्य स्त्रीष्वेव सम्भवात् स्त्रीलिङ्गम् एव उदाहृतम् इति हरदत्तं पुरस्कृत्य कथयति इदम् अत्र। यथा पूर्वं हरदत्तवचनमादाय विवेचनं कृतवान् किल, तद्वत् अत्रापि कथयन् अस्ति। नाम पुत्रघातस्य स्त्रीष्वेव सम्भवः भवति, न तु पुरुषेषु इति। स्त्रीलिङ्गमेव उदाहृतं, नाम पुत्रहती इत्येव उदाहृतं, पुत्रहतः इति नोदाहृतं। यदि तु क्वचित् तादृशः प्रसङ्गः लभ्येत, नाम यत्र हतः पुत्रः येन अथवा पुत्रः हतः येन, नाम हन्ता यदि पुल्लिङ्गे वर्तते तर्हि तु तत्र विकल्पेन पुत्रहतः इति उदाहरणं भवितुम् अर्हति, परन्तु तादृशः पुरुषेषु व्यवहारः न दृश्यते इति अयं कथयति। स्त्रीष्वपि तादृशः व्यवहारः भवति वा इति तु द्रष्टव्यम्। अथवा किम् ऐतिह्यम् अत्र एतादृश उदाहरणस्य दाने ऐतिह्यं किम् इतिहासे काचित् अथवा काश्चन तादृश्यः स्त्रियः जाताः वा याभिः स्वीयाः पुत्राः एव हन्यन्ते स्म। अतः ऐतिह्यं वा अत्र द्रष्टव्यम्, अन्यथा स्त्रीषु अपि अयं स्वभावः क्व भवति, न खलु भवति। का वा स्त्री स्वकीयान् पुत्रान् हन्तुमिच्छति इति चेत् वयम् अद्यतनलोके यदि अन्वेष्टुमपि गच्छामः तथापि काचित् न लभ्येत तादृशी, एवं खलु। तादृश्यः तु लभ्यन्ते, याः कदाचित् अवाञ्छितगर्भधारणकारणात् ओहो एषः गर्भे एव मारणीयः अन्यथा मम अपमानं स्यात् अथवा कानीयः एव उत्पन्नः स्यात्, तन्मा भवतु इति कृत्वा तस्य हननं कुर्वन्ति इति तादृश्यः तु लोके दृश्यन्ते। परन्तु तादृश्यः अपि अपवादभूताः सर्वथा भवन्ति इति तु वक्तुं न शक्यते। अस्तु, तथापि आचार्येण तत्र नादिन्याक्रोशे पुत्रस्य इति सूत्रम् आरब्धम्, अतः निश्चयेन किमपि ऐतिह्यम् अत्र वर्तते, अथवा क्वचित् स्त्रीषु एतादृशः स्वभावः लक्ष्यते, यत् स्वभावं पुरस्कृत्य अत्र एतादृशम् उदाहरणं प्रदत्तम् इत्यर्थः। एवं किल, अथवा एतादृशी चर्चा अत्र आरब्धा इत्यर्थः। अस्तु, अग्रिमम् उदाहरणं पश्यामः। तत्र किं कथयति, पुत्रहतीति कथयति अग्रे, द्वित्वाभावे रूपं, नाम अत्र द्वित्वं नास्ति। कुतः? यत् विकल्पः आरब्धः खलु, वा हतजग्धयोः इत्यनेन विकल्पः खलु आरब्धः, अतः एवं किल। अग्रे कथयति, एवं पुत्रजग्धीति, जग्धशब्दे परतः अपि खलु विकल्पेन द्वित्वं पुत्रशब्दस्य यरः कथयति। तत्र जग्धविषये तत्र विग्रहः कथं, पुत्रः जग्धः यया, जग्धः नाम भुक्तः,
एवं किल। सा भवति पुत्रजग्धी इति। एवं वा न वा? तत्र जग्ध इत्यस्य अयमेव किल अर्थः। जग्धो नाम भुक्तः इत्येव अर्थः। तदेव अदधातोः तत्र घस्लादेशे सति एतादृशं रूपं सिद्ध्यति, तस्य च रूपसिद्धिः अग्रे भविष्यति। नाम जग्धः नाम भुक्तः इत्येव अर्थः। नाम स्वकीयं पुत्रमेव खादति या सा पुत्रजग्धी, नाम द्वित्वयुक्तं रूपं भवति, पक्षे द्वित्वरहितमपि रूपं भवति पुत्रजग्धी इति। पूर्वम् उक्तरीत्या नाम षिद्गौरादिभ्यश्च इति गौरादिगणे अस्यापि शब्दस्य अन्तर्भावं कृत्वा तत्र स्त्रीप्रत्ययपरकः प्रत्ययः नाम स्त्रीप्रत्ययः तत्र वक्तव्यः ङीष् इति। नाम पुत्रजग्धी इति रूपं सिद्ध्यति इत्यर्थः। अतः एव उक्तवान् एवं पुत्रजग्धी इति। नाम यथा पुत्रहति इत्यत्र रूपद्वयं साधितं, तद्वत् पुत्रजग्धी इत्यत्रापि रूपद्वयं सिद्ध्यति, द्वित्वयुक्तं द्वित्वरहितं च इत्यर्थः। एवं खलु। ततः अग्रे कश्चन विचारः उच्यमानः वर्तते, पश्यामः किं कथयति। अनचि चेति द्वित्वविकल्पे सिद्धे पुत्रशब्दस्य क्तान्ते चेत् हतजग्धयोः एव आक्रोशे एव इति नियमार्थं वार्तिकम् इत्याहुः इति। एवं वा न वा? नाम पुत्रहति पुत्रजग्धी इत्यत्र द्वित्वस्य विकल्पः खलु वक्तव्यः। नाम एकस्मिन् पक्षे द्वित्वं भवतु, अपरस्मिन् पक्षे द्वित्वं न भवतु, एतावदेव खलु उद्देश्यं। तर्हि अनचि च इत्यनेनैव सिद्ध्यति खलु। अचः परस्य यरो द्वे वा स्तः न तु अचि इति खलु उच्यते। अतः अनचि च इत्यनेन एव अत्र द्वित्वयुक्तं द्वित्वरहितं च रूपं लप्स्यते। पुत्रहति पुत्रजग्धी इत्यादिषु। तर्हि किमर्थमिदं वाक्यम् इत्याशङ्कायाम् अत्र स्पष्टीकरणं क्रियमाणं वर्तते। केन? व्याख्यात्रा। तत् पश्यन्तु किं कथयति। अनचि च इति द्वित्वविकल्पे सिद्धे पुत्रशब्दस्य क्तान्ते चेत्, नाम पुत्रशब्दस्य क्तान्तशब्दे परतः क्तान्ते चेत् हतजग्धयोः एव नाम हत इति क्तान्ते शब्दे परतः अथवा जग्ध इत्यपि क्तप्रत्ययान्तमेव वर्तते। तत्रापि प्रत्ययः क्तः इत्येव वर्तते, अथवा तदेव तप्रत्ययान्ते जग्धशब्दे परतः एव च। नाम तत्र नियमः क्रियते। नियमार्थमिदं वार्तिकं सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति। अनचि च इत्यनेनैव सिद्धं, तर्हि किमर्थमिदं वार्तिकम् इति चेत् नियमाय। नियमः कः? नाम पुत्रशब्दस्य यदि द्वित्वं कर्तव्यम्, एवं खलु। नाम द्वित्वस्य विकल्पः यदि वक्तव्यः अथवा पुत्रशब्दस्य यदि विकल्पः कर्तव्यः, तर्हि हतजग्धयोः एव परयोः, एवं खलु। हत इति क्तान्ते परतः एव अथवा जग्ध इति क्तान्ते परतः एव, अपि च आक्रोशे गम्यमाने एव तत्र विकल्पः भवतु, अन्यथा विकल्पो न भवतु इति, अन्यथा द्वित्वमेव न भवतु इति नियमार्थम् इदं वार्तिकम् इत्यर्थः। नाम एतादृशः नियमः विवक्षितः वर्तते, अतः इदं वार्तिकम्। अतः व्यर्थम् इदम् इति तु न चिन्तनीयं, वा न वा? नाम अनचि च इत्यनेनैव सिद्धम्, अतः वार्तिकमिदं व्यर्थम् इति तु न। कुतः? सिद्धे सति आरभ्यमाणः विधिः तत्र नियमाय भवति इति अस्माभिः तत्र पूर्वं पठितमेव अस्ति। समीचीनम्। अतः एतावान् कश्चन विशेषः भवति अत्र सूत्रे। इदानीम् अग्रे यत् सूत्रं वर्तते तद्वयं पठामः। नाम वार्तिकसहिते एतावति सूत्रे अयं विशेषो भवति इत्यर्थः। स च विशेषः अस्माभिः दृष्टः एव। अस्तु।
अग्रे तत्र सूत्रं भवति त्रिप्रभृतिषु शाकटायनस्य इति। इति सूत्रम् इदानीम् अग्रे पठ्यते। सूत्रस्य पदच्छेदं यदि पश्यामः तर्हि तत्र त्रिप्रभृतिषु इति एकं पदं भवति, प्रथमं पदं भवति। सप्तमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। ततश्च शाकटायनस्य इति पदान्तरं भवति। शाकटायनस्य इति षष्ठी विभक्तेः तत्र एकवचनान्तं पदं भवति। अत्र त्रिप्रभृतिषु इत्यस्य कथं विग्रहः कर्तव्यः इति चेत् त्रयः प्रभृतयः येषां ते त्रिप्रभृतयः तेषु त्रिप्रभृतिषु इति अत्र बहुव्रीहिसमासः ज्ञातव्यः, नाम बहुव्रीहिसमासः अत्र वर्तते इत्यर्थः। अस्तु, तत्र व्याख्यात्रा किमुच्यमानम् अस्ति तत् पश्यामः। कथयति त्रिचतुरादिषु हल्षु संयुक्तेषु, नाम यत्र त्रयः वा चत्वारः वा हलः अर्थात् अथवा व्यञ्जनानि यत्र संयुक्तानि भवन्ति तत्र कथयति आद्यस्य अचः परस्य यरः, एवं किल, द्वित्वं शाकटायनमते इति। नाम आद्यस्य अचः परस्य, एवं किल, नाम अचः परः यः वर्तते आद्यः यर्, तस्य द्वित्वं शाकटायनमते भवति। मतान्तरे तु न इत्यर्थः, नाम अन्यस्मिन् मते तु न भवति इति, एवं किल। तत्र मूले अपि सूत्रार्थः यः उक्तः तं सूत्रार्थं पश्यामः। मूले किमुक्तं तदेव, त्र्यादिषु वर्णेषु संयुक्तेषु वा द्वित्वम् इति। नाम त्र्यादयः वर्णाः तादृशाः वर्तन्ते, नाम त्रयः वा चत्वारः वा वर्णाः यत्र संयुक्तवर्णाः वर्तन्ते तत्र अचः परः यः यर् वर्तते, नाम तत्संयोगवर्णेषु यः आद्यः हल् वर्तते अथवा आद्यः यः यर् वर्तते, यर् अपि हलि एव अन्तर्भवति खलु, आद्यः यः यर् वर्तते तस्य द्वित्वं शाकटायनमते भवति, अन्येषां मते तु न भवति इति। शाकटायनस्य नामग्रहणसामर्थ्यादेव अत्र द्वित्वं सिद्धं भवति, नाम विकल्पः सिद्धः भवति। नाम शाकटायनमते एषा व्यवस्था भवति, अन्येषां मते तु न भवति इत्यर्थः। एवं खलु। अतः कथयति उदाहरति, किम् उदाहरति, इन्द्रः इन्द्रः इति। तर्हि इन्द्र इति उदाहरणे अवधानेन यदि पश्यामः तर्हि केषु केषु वर्णेषु अत्र संयोगः वर्तते, नाम संयुक्तहलः अत्र के वर्तन्ते, नाम अच अव्यवहिताः हलः अत्र के वर्तन्ते चेत् नकारः दकारः रेफश्च इति त्रयाणां व्यञ्जनानाम् अत्र संयुक्तत्वं वर्तते। नाम अत्र अच अव्यवहिताः एते त्रयः वर्णाः वर्तन्ते। अतः सत्सु एषु त्रिषु संयुक्तेषु वर्णेषु तत्र किमुक्तं, नाम आद्यस्य अचः परस्य, नाम अचः परः यः आद्यः यर् वर्तते तस्य द्वित्वं भवति। तर्हि पश्यन्तु, इन्द्रः इत्यत्र अच्कः इति चेत् इकारः, तस्मात् परतः यर् प्रत्याहारस्य वर्णः वर्तते वा,
इति चेत् वर्तते। कः? नकारः। नकारः इयर प्रत्याहारे अन्तर्भवति वा इति चेत् सत्यं, इयर प्रत्याहारे अन्तर्भवति। किञ्च संयुक्ताः ये वर्णाः अत्र वर्तन्ते त्रयः, न दर, तेषु किं सः प्रथमः वर्तते इति चेत् अस्ति, अतः तस्य द्वित्वं भवति इत्यर्थः। अतः मूले पश्यन्तु, प्रथमं रूपं यद्दत्तं तत्र नकारद्वयं वर्तते, नाम तदेव आद्यस्य हलः तत्र द्वित्वात् एवं रीत्या रूपं लब्धं वर्तते। इ न द्रः इति शाकल्यमते भवति इत्यर्थः। मतान्तरे तु न इत्यर्थः, नाम मतान्तरेण भवति। अतः तत्र व्याख्याता कथयति, इन्द्र इति नकारस्य द्वित्वविकल्पः, नाम तदेव पक्षे तु, नाम येषां मते अस्य आद्यस्य यरः द्वित्वं न भवति, तत्र तु एकः एव नकारः श्रूयते इत्यर्थः। अतः एकनकारयुक्तं रूपं तत्र इन्द्रः इति भवति। एवं खलु? शाकटायनमते एव अत्र आद्यस्य यरः द्वित्वं भवति, अतः नकारद्वयं तत्र श्रूयते इन्द्रः इत्यत्र। एवं किल? इति एतादृशमेव अन्यदुदाहरणमेकं प्रस्तौति। किं? राशिष्ट्रम् अथवा राष्ट्रम् इति। तत्र कथयति, किं कथयति पश्यन्तु। राष्ट्रम् इत्यत्र षकारस्य द्वित्वविकल्पः इति। तत्र अत्रापि त्रयः वर्णाः वर्तन्ते, येषु संयोगः वर्तते। षकारः, टकारः, रेफः, राषिट्, षटर, षकारः, टकारः, रेफः, येषु तत्र संयुक्तत्वं वर्तते, संयोगः वर्तते। अतः त्रिप्रभृतिषु शाकटायनस्य इत्यनेन किमुक्तं? नाम अचः परः यः यर्, नाम तेषु त्रिप्रभृतिषु यः प्रथमः यर् वर्तते तस्य शाकटायनमते द्वित्वं भवति। अतः वयं पश्यामः, अचः परः, नाम रा इत्यत्र रेफोत्रवर्ती यः अच् वर्तते आकारः, तस्मात् परः यः यर्, सः कः? ष इति। एवं किल? तस्य द्वित्वं भवति इत्यर्थः। अतः भवन्तः तत्र मूले पश्यन्तु, प्रथमं रूपं यद्दत्तं वर्तते तत्र षकारः द्विः लिखितः, नाम वारद्वयं लिखितः। अतः रा ष ष ट्रम् इति एकं रूपं शाकटायनमते यत्र द्वित्वं भवति। येषां मते यत्र अस्य द्वित्वं न भवति तत्र तु एकषकारयुक्तमेव रूपं लभ्यते, राष्ट्रम् इति। एवं खलु? अतः किं कथयति इति चेत्, व्याख्याता किं कथयति? राष्ट्रम् इत्यत्र षकारस्य द्वित्वविकल्पः, तावदेव। षकारस्य द्वित्वविकल्पेन अस्माकं पुरतः रूपद्वयं लब्धमेव, अस्माभिः च साधितमेव वर्तते इत्यर्थः। समीचीनम् इति एतावान् विशेषः अस्य सूत्रस्य अस्माभिः दृष्टः। नाम त्रिप्रभृतिषु संयुक्तेषु वर्णेषु शाकटायनाचार्यस्य मतेन द्वित्वं न भवति इति दृष्टम्। एवमेव अन्यानि उदाहरणानि अपि द्रष्टुं शक्यन्ते। उष्ट्रः इति अस्ति उदाहरणं, तत्रापि षकारस्य द्वित्वं भवितुम् अर्हति। उषष्ट्रः अत्र न दत्तानि, परन्तु अस्माभिः तानि अपि चिन्तयितुं शक्यन्ते। वृत्तिकारेण दत्तानि सन्ति, काशिकाकारेण इत्यर्थः। एवमेव भ्राष्ट्रम् इति, नाम यस्मिन् पात्रे बीजानां भर्जनं क्रियते सः पात्रविशेषः भ्राष्ट्रम् इत्युच्यते। अतः अत्रापि षकारस्य तत्र द्वित्वं भवितुम् अर्हति। भ्रा षष्ट्रम् अथवा एकषकारयुक्तः अपि प्रयोगः तत्र साधुरेव। अतः भ्राष्ट्रम् इति तत्र सिद्ध्यति। समीचीनम्। अस्तु, ततः परतः तत्र
नाम ततः अग्रे तत्र सूत्रं वर्तते, अष्टाध्यायीक्रमानुसारमेव वर्तते। तत्र नादिन्याक्रोशे पुत्रस्य इति यत् सूत्रं वर्तते, त्रिप्रभृतिषु शाकटायनस्य इति च यत् सूत्रं वर्तते, तयोः मध्ये एकं सूत्रं पठितं भवति अष्टाध्यायीक्रमे, शरोची। तस्य विषये चर्चा अन्यत्र करिष्यते। अचिपरतः शरः न द्वे, नाम द्वित्वनिषेधः एव तेन क्रियते। कर्षति वर्षति इत्यादीनि उदाहरणानि भवन्ति। तत्तु तत्र प्रकरणान्तरे पठिष्यते तत्सूत्रं। सद्यः तत्सूत्रं त्यक्तं वर्तते, अतः ततः अनन्तरम् अस्माभिः त्रिप्रभृतिषु शाकटायनस्य इति सूत्रं व्याख्यातं। तदनन्तरम् इदानीम् अग्रिमं सूत्रं वर्तते सर्वत्र शाकल्यस्य इति। सर्वत्र शाकल्यस्य इत्यत्र सर्वत्र इति भवति अव्ययपदम्, एवं खलु। यदा त्रल् इति तस्य अन्ते वर्तते, अतः अव्ययत्वं तस्य वर्तते। त्रलन्तानाम् अव्ययत्वं भवति। त्रल् इति प्रत्ययः त्रलः त्र इति अवशिष्यते। त्रल् इति प्रत्ययः तद्धितप्रत्ययः भवति। केचन तद्धितप्रत्ययाः ये सन्ति ते येभ्यः विधीयन्ते तेभ्यः तेषां विधानानन्तरं निष्पन्नं यद् रूपं भवति तद्रूपम् अव्ययभूतं भवति, अथवा अव्ययम् इति नाम्ना व्यवह्रियते इत्यर्थः। एवं खलु। अतः अत्रापि सर्वत्र इति अव्ययं वर्तते। सप्तम्यास्त्रल् इति सूत्रं तद्धितेषु पठिष्यते, तच्च तत्रैव स्पष्टीभविष्यति। अत्र परिचयात्मकदृष्ट्या उक्तं तावदेव। यथा अत्र तत्र कुत्र सर्वत्र इत्यादीनि अव्ययानि भवन्ति तद्वद् इदमपि इत्यर्थः। शाकल्यस्य इति तत्र षष्ठीविभक्तेः एकवचनम् अस्ति एव। प्राक्तनसूत्रे शाकटायनः ऋषिः स्मृतः, इदानीं शाकल्यऋषिः स्मर्यमाणः वर्तते, अथवा व्याकरणस्य कश्चन प्रवर्तकः, तस्यापि किञ्चन स्वकीयं व्याकरणम् अस्ति, अतः तस्य इदानीं स्मरणं क्रियमाणं वर्तते। कथयति न द्वे, क्षन्तव्यः, अत्र अनुवर्तनं यस्य यस्य भवति, कस्य भवति, एकं तु न, कुतः, नादिन्याक्रोशे पुत्रस्य इत्यनेन न इति अनुवर्तते। ततः शाकल्यस्य, क्षन्तव्यः, अचोरहाभ्यां द्वे इत्यतः द्वे इति अनुवर्तते। शाकल्यस्य तु अत्रैव वर्तते, संहितायाम् इति च अधिकारः अस्त्येव। अस्तु, तदेव कथयन्नस्ति व्याख्याता, नेत्यनुवर्तते, नाम न इत्यस्य अनुवर्तनं भवति। अस्तु, अग्रे पश्यामः। सूत्रार्थविषये मूले तु एतावदेव उक्तं। किमुक्तं? द्वित्वन्न, एवं किल। सर्वत्र शाकल्यस्य इत्यस्य कथनवेलायां किमुक्तं? द्वित्वन्न, नाम सर्वत्र, नाम शाकल्यस्य मते सर्वत्रापि द्वित्वं न भवति इत्यर्थः। व्याख्याता कथयति इतोपि स्पष्टीकुर्वन् विषयं, यत्र यत्र द्वित्वं विहितं, नाम एतावता यत्र यत्र अस्माभिः द्वित्वं पठितं पूर्वं, तत्र तत्र शाकल्यस्य ऋषेः मते द्वित्वं न भवति इत्यर्थः। नाम शाकल्यस्य ऋषेः मते तत्र द्वित्वं न भवति। इदानीं शाकल्योपि ऋषिः वर्तते, अतः तदीयं मतमपि स्वीकर्तव्यम् अस्माभिः। तदीयमपि मतं स्वीक्रियते, अन्येषामपि मतं स्वीक्रियते, अतः अत्र अस्माकं कृते तु विकल्पः उत्पन्नः भवति। एवमेव तत्र तत्र शास्त्रेषु अपि अन्यविधविधानेषु अपि कदाचित् एकः ऋषिः तस्य विधेः निषेधं कथयति, अपरः ऋषिः तस्य विधेः प्रवृत्तिं कथयति। अतः तादृशसन्दर्भे अस्माभिः तत्र विकल्पः ज्ञेयः इत्यर्थः। विकल्पः यदि पुरतः अस्ति तर्हि तु यस्य कस्यापि वयं तत्र विधानं कर्तुं शक्नुमः, तत्र नास्ति संशयः। एवं किल। अतः कथं सूत्रार्थः उक्तः? यत्र यत्र द्वित्वं विहितं तत्र तत्र शाकल्यस्य ऋषेः मते द्वित्वं न भवति इत्यर्थः। अस्तु, तदनन्तरम् उदाहरणं द्रष्टव्यम्। एतेन तु
व्याख्यात्र उदाहरणं न चर्चितं, परन्तु मूले यद् उदाहरणमुक्तं तत्र अस्माभिः द्वित्वस्य प्राप्तिं प्रकटय्य तस्य निषेधः शाकल्यमते वक्तव्यः। किम् उदाहरणम्? अर्कः ब्रह्म, एवं खलु। अर्कः इत्यत्र तदेव अनचि च इत्यनेन द्वित्वं खलु प्राप्तं भवति, एवं वा न वा? यतः तत्र अचः परस्य यरो द्वे वा स्तः, तर्हि अर्कः इत्यत्र अच्कः तस्मात् परतः यर्कः इति चेत् रेफः, तस्य द्वित्वं स्यात्। परन्तु निषेधः क्रियते केन? शाकल्याचार्येण। एवमेव अग्रे ब्रह्म इत्यत्र ब्र इत्यत्र वर्तते अकारः वा न वा? सः अच्रूपः। अतः तस्मात् अचः परस्य यरः कः वर्तते? सः यर् तत्र इति चेत् ब्रह हकारः खलु। अचः परस्य यरः द्वे वा स्तः, हकारः यर् प्रत्याहारे अन्तर्भवेत् वा? न खलु भवेत्। यतः यर् प्रत्याहारः कुतः आरब्धः? हयवर्ट् इत्यस्य यकारात् आरब्धः। क्व यावत्? शशसर् इत्यस्य रेफं यावत्। अतः यर् प्रत्याहारे हकारस्तु नान्तर्भवति। तर्हि ब्रह्म इत्यत्र द्वित्वं केन? अस्तु, हकारात् परतः यः वर्तते मकारः, सः यरि अन्तर्भवति वा इति चेत् मकारः यर् प्रत्याहारे अन्तर्भवति। अतः अनचि च इत्यनेन न, अचोरहाभ्यां द्वे इत्यनेन तत्र द्वित्वं प्राप्तं भवति। पठिष्यते यत् सूत्रम् अस्माभिः, अचोरहाभ्यां द्वे इति अग्रे पठिष्यते। किं कथ्यते तेन? अचः पराभ्यां रेफहकाराभ्यां परस्य यरो द्वे वा स्तः। तर्हि अचः परः अत्र नाम ब्र इत्यत्र विद्यमानः यः अकारः, तस्मात् परः अत्र हकारः वर्तते एव खलु। अतः तस्मात् हकारात् अपि परतः यः यर् वर्तते, कः वर्तते? मकारः। अतः तस्य मकारस्य द्वित्वं प्राप्तं, तच्च शाकल्यस्य मते न भवति इत्यर्थः। शाकल्याचार्येण तत्र निषेधः कथ्यते इत्यर्थः। एवं किल। ब्रह्म इत्यत्र निश्चयेन अचोराभ्यां द्वे इत्यनेनैव प्राप्तिः वर्तते। अस्य तु तत्र प्राप्तिरेव नास्ति। कस्य? अनचि च इत्यस्य तु प्राप्तिरेव नास्ति। कुतः? यतः हकारस्य द्वित्वं तेन हकारः यरि नान्तर्भवति। यश्च यर् सः अचः परः नास्ति, अतः अनचि च इत्यस्य अत्र प्रवृत्तिः नास्ति इत्येव तत्र चिन्तनीयम्। अचोरहाभ्यां द्वे इति यत् सूत्रम् अग्रे पठिष्यते तेन अत्र द्वित्वप्राप्तिः वक्तव्या इत्यर्थः। समीचीनम्। एतावान् विशेषः एतत् सूत्रगतः वर्तते इति। एवञ्च द्वित्वविधायकानि कानिचन सूत्राणि अस्माभिः पठितानि। इतः अग्रेपि द्वित्वविधायकानि द्वित्राणि सूत्राणि वर्तन्ते एव। तत्र दीर्घादाचार्याणाम् इत्यत्र अपि च इतोपि विशेषस्तु अस्माभिः अचोरहाभ्यां द्वे इत्यत्र पठनीयः वर्तते। स च विशेषः अग्रिमपाठे पठिष्यते। एवञ्च अद्य तावत् ये विषयाः पठिताः, कुतः आरभ्य? तदेव अनचि च इति सूत्रादारभ्य तस्य कश्चन विचारः यः अवशिष्टः आसीत्, अपि च वार्तिकानि यानि आसन्, ततः आरभ्य पुनः त्रिप्रभृतिषु शाकटायनस्य अपि च सर्वत्र शाकल्यस्य एतावत्पर्यन्तः विषयः अस्माभिः ध्यानेन पठनीयः।
अग्रिमाय द्वित्वविचाराय च सिद्धिर्भाव्यम् इतोपि द्वित्वसम्बद्धं सूत्रद्वयम् अग्रे पठनीयम् अस्ति। अद्यतनपाठस्य अत्रैव उपसंहरणं क्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अत्सन्धिप्रकरणस्य 19 पाठः एषः सम्पन्नतां गतः।